अथ श्रीनवदुर्गास्तोत्रं नवदुर्गास्तोत्रम् चन्द्रार्धकृतशेखरां वृषारुढां शूलधरां शैलपुत्री यशस्विनी तथा नाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चन्दकोपास्त्रकैर्युता प्रसादन्तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं हृदिराप्लुतमेव च तथा न हस्तपद्माभ्यां कूष्माण्डाशुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासु शार्दूलवरवाहना कात्यायनी शुभं दद्या देवी दानवघातिनी एकवेणी जपाकर्ण खरा स्थिता लम्भोष्टी कणिकाकर्णी तैलभ्यक्तशरीरिणी वदनां मूर्ध्वजा कृष्णा श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः शुभं दद्यान् महादेव प्रमोददा सिद्धगन्धर्वयक्षाद्यैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदासिद्धिदायिनी इति श्रीनवदुर्गास्तोत्रं सम्पूर्णम्